नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् इति। तर्हि अनुत्तमः इति विषये गतदिने चर्चितं। पुनः धुराधर्षः इति विषये किञ्चित् चर्चितमासीत्। अनुत्तमः इत्युक्ते एतदपेक्षया अन्यः उत्तमः नास्ति इति। तत्समानः एव नास्ति, उसके समान ही कोई नहीं है। ततः अधिकः कः अस्ति, कथं भवति इति, उससे ज्यादा कौन हो सकता है। तर्हि तादृश तत्र विश्वरूपं तस्य अस्ति। तत्र अनुत्तमः इति विषये तत्र दृष्टं। पुनः दुराधर्षः इति विषये हम्म, दुःखेन आधर्षः, दुःखेन आदर्शः दुराधर्षः इत्येवम्, अथवा कष्टेन दुष्टान् तत्र धर्षयति इति दुराधर्षः। तत्र दुष्टैः धर्षितुम् अशक्यः, दुष्टों से कोई पीड़ित हो नहीं सकता है, तर्हि दुराधर्षः इत्येवं तत्र एवमस्ति। तर्हि तदपेक्षया उत्तमः नास्त्येव इति अस्ति चेत् उससे उत्तम कोई नहीं है, तो कथं कश्चन तं नाशयितुं शक्नोति इति तत्र विषयः अस्ति। दुराधर्षः इत्युक्ते केनापि व्यक्तिना वचनेन वा तस्य पीडनं वा तस्य निन्दा वा कर्तुं न शक्यते इत्येवम् अर्थः स्वीकर्तुं शक्नुमः। तर्हि गतदिने एवं चिन्तितं, तत्र सर्वत्र परमात्मा एव अस्ति चेत् दुष्टाः इति कथं भवन्ति, दुराधर्षः इति कथम् इति चेत् तत्र एवं चिन्तितम् आसीत् खलु। यथा वयं किमर्थं गेम् क्रीडामः, अस्माकम् इच्छा अस्ति एतादृशं जगत् किमपि द्रष्टव्यम्, अत्र क्रीडा क्रीडनीया, तत्र किमपि पायिण्ट्स् यदा गेम् क्रीडामः तदा केवलम् अस्माकं लक्ष्यं केवलं पायिण्ट्स् न भवति, तत्र कष्टेन यथा वयम् अग्रे आगच्छामः तदेव मुख्यं भवति खलु। तत्र उद्देशपूर्वकं तत्र कष्टं योज्यते गेम मध्ये। गेम में उद्देश्यपूर्वक कष्ट को मिलाकर रखते हैं। तर्हि तादृशमेव अत्रापि अस्ति इति सामान्यरूपेण चिन्तितम्। इतोपि सम्यक् रूपेण चिन्तनीयम् अस्ति। अस्तु, दुराधर्षः इत्युक्ते धर्षितुम् अशक्यः इति। इसको दर्शन करना अशक्य है, पीडनम् अशक्यम्, अथवा एतस्य उपरि आधिपत्यं कर्तुं कोऽपि न शक्नोति इति। परमात्मनः अपि उपरि अधिपतिः भवितुं नार्हति, परमात्मा से भी ऊपर अधिपति नहीं बन सकता है, एवमस्ति। तर्हि परमात्मा यदि दुष्टानां विषये वयं तथा निन्दनं कुर्मः, दुष्टाः, एते दुष्टाः, किमर्थं भगवान् एतान् पृथिव्यां स्थापयति? यदि सः करुणामयी अस्ति तर्हि तान् सर्वान् तत्र अ, अ, प्रेषयतु अन्यत्र, अथवा यदि करुणामयी अस्ति तर्हि अन्यथा करोतु, तेषां नाशं साक्षात् करोतु, अथवा तेषाम् उत्पत्तिरेव मास्तु इत्येवं वक्तुं शक्यते। किन्तु यदा वयं क्रीडां क्रीडामः तदा तु एवमेव भासते, अरे एतस्मिन् क्षणे इस संदर्भ में मेरा जो गेम ओवर हो रहा था, गेम ओवर जायमानम् आसीत्, तत् न भवति चेत् सम्यक् भवति स्म, एक बार नहीं होता तो अच्छा होता, एवं वयं चिन्तयामः। यदि सर्वं निष्कासयामः, जो सारे मुश्किलों को निकाल कर गेम खेलते हैं, तो तथा संतोषः अपि न भवति क्रीडनस्य, खेलने का मजा भी नहीं आता है। तर्हि तथैव इदं जगदपि, तत्र जगति बहुविध क्लेशाः सन्ति, अथवा सर्वविध विषयाः सन्ति।
एतत् सर्वम् अस्माकम् इच्छा अस्ति, हमारा ही इच्छा है ऐसे दुनिया को देखना। तर्हि तदर्थमेव तादृशं कर्म एव कुर्वन्तः स्मः। वैसे ही कर्म हम कर रहे हैं, हमारे इच्छा के हिसाब से। तर्हि ये यथा मां प्रपद्यन्ते तान् तथैव भजाम्यहम् इति रीत्या जो जैसे मेरा भजन करते हैं, यथा मम भजनं कुर्वन्ति, तथा अहं फलं ददामि इत्येवं रीत्या, तथा अहम् आगच्छामि इति रीत्या दुष्टाः दुष्टरीत्या चिन्तनं कुर्वन्ति, तर्हि तादृशमेव फलं ददाति। दुष्टाः दुष्टविषयान् भजन्ते, दुष्टविषयों को भजन करते हैं, तर्हि तथैव सः अपि दुष्टविषयस्य फलमेव ददाति इति अस्ति। अस्तु, एतत् सर्वं जातं। पुनः कृतज्ञः इति अग्रिमनाम कृतज्ञः। कृतं जानाति इति कृतज्ञः। कृतं जानाति। कृतम् इत्युक्ते किया हुआ, जानाति जानता है। किं कृतम् इति जानाति कृतज्ञः इति। एतत्तु सामान्यतया आङ्ग्लभाषायां किं वदन्ति एतस्य कृते? थैंकफुलनेस इति वा? अथवा अन्यः कोऽपि शब्दः अस्ति वा? अस्तु, एवमेव कृतज्ञः इति विषये अन्ये केऽपि शब्दाः भवेयुः। अधुना भाष्ये पश्यामि किमस्ति इति। प्राणिनां पुण्यापुण्यात्मकं कर्म कृतं जानाति इति कृतज्ञः। कृतं किया हुआ को जानता है। प्राणिनां पुण्यात्मकं कर्म, जो पुण्य कर्म अपुण्य कर्म जो होता है, द्वयमपि कृतं जानाति, जो किया गया है उसको जानता है, सः कृतज्ञः अस्ति। यत् कृतं तत् जानाति इति। तर्हि यत्र पुष्पाद्य पुष्पाद्यल्पमपि प्रयच्छतां मोक्षं ददाति वा इति कृतज्ञः इत्युक्ते, कृतज्ञता इत्युक्ते सः किमपि पत्रपुष्पम् इति अल्पं प्रयच्छामः चेदपि, यथा सः तु सम्पूर्णब्रह्माण्डस्य नायकः अस्ति, तेनैव अस्मभ्यं सर्वं दीयते। तत्रापि वयम् अत्यल्पं दद्मः चेत्, अस्माकं समीपे विद्यमानम् अत्यल्पं पुण्यं पापं तत्र पत्रं पुष्प पुष्पादि अल्पमपि दद्मः चेत् सः मोक्षाख्यं पदवीं ददाति, तत्र मोक्षं ददाति इति कृतज्ञः, वो कृतज्ञः, वो यत् अस्माभिः कृतं तदर्थं तत्सर्वं सः जानाति। पुनः तदर्थं सः उत्तमं फलं ददाति अस्माकं कृते इति। यथा उदाहरणार्थं तत्र राजानः अथवा केचन भवेयुः, अथवा उन्नतपदे ये स्थिताः ते भवन्ति, तेषां कृते एकवारं किमपि उपकारः कृतः इति चिन्तयामः। तर्हि लघु उपकारः अस्ति चेत् ते अन्यस्मिन् दिने कश्चन सहायं पृच्छति, तर्हि हे एषः किं कृतवान्, सर्वमहमेव कृतवान् इत्येवं चिन्तयन्ति। इत्युक्ते एषः किं सहायं कृतवान्, एतस्य सहायं वा, एतस्य कृते एवम् एक्स्पेक्टेशन् अस्ति वा एतस्य इत्येवं निन्दामपि कुर्वन्ति। कृतज्ञता कृतघ्नाः इति। कृतं हन्ति इति कृतघ्नाः, जो करते हैं उसको हनन करने वाले, कृतघ्नता इति। तर्हि कृतघ्नाः अपि भवन्ति, किन्तु केचन भवन्ति अल्पम् अल्पमपि सहायं सर्वदा स्मरन्ति, स्मृत्वा तत्र प्रत्युपकारं कुर्वन्ति, अथवा किमपि तत्र अ, अ, किमपि कुर्वन्ति तद्विषये, कृतज्ञता इति उच्यते। तथैव एषः तु एतस्य तु कापि समस्या नास्ति, किमपि दातव्यम् इत्यपि नास्ति, कुछ देना है ऐसा भी नहीं है। तथापि सः किं करोति, कृतं जानाति, कृतज्ञः अस्ति, ओ एषः पत्रमेव ददाति,
भवतु, लघुपत्रमस्ति वा? भवतु, पत्रं भावनया ददाति खलु, इत्येवम् अल्पमपि तत्र अस्ति इति कृतज्ञता इति विषये आगतम्। पुनः कृतिः, कृतिः इति अग्रिमं नाम पुरुषप्रयत्नः कृतिः, क्रिया वा सर्वात्मकत्वात् तदा तदाधारतया वा लक्ष्यते कृत्येति वा इति कृतिः। कृतिः इत्युक्ते पुरुषप्रयत्नः कृतिः इति यत्र दत्तमस्ति। पुनः क्रिया वा कृतिः, क्रिया से जो होता है वो भी कृति है। सर्वात्मकत्वात् तदाधारतया वा लक्ष्यते कृत्येति वा लक्ष्यते कृत्येति वा कृतिः। अस्तु, कृतिः इति शब्देन भवतां मनसि किं किम् आगच्छति? कृति शब्द सुनते ही क्या-क्या मन में आता है? हुँ? कृतिनीति शब्दः यथा आकृति, विकृति, अ, संकृति इत्यादि शब्दं वयं श्रुतवन्तः। आकृति इत्युक्ते शेप् इति। कृतिशब्दः नपुंसकलिङ्गे कृतिन् इति अस्ति। कृतिः इति निप् ओ कृतिन् निपुणः, पंडितः इत्यपि अस्ति। इत्युक्ते जो कर चुका है, यः कृतवान् सर्वम् इति, सः पंडितः। साधुः, पुण्यवान् इति शब्दरत्नावलिः। यथा रघौ गृहाणशास्त्रं यदि सर्ग एष ते न खल् न खल्वनिर्ज न खल् न खलु अनि अनिर्जित्य रघुं कृती भवान इत्युक्ते ओह कृति इत्युक्ते जो कर चुका है वो कृति है। कृति विद्वान इति अर्थः। कृतिन् इति कृतिः भावः इत्येवम् अस्ति। इत्युक्ते एतत्तु कृतिः इति शब्दः नास्ति, एतत्तु भिन्नशब्दः अस्ति। अस्तु, अत्र शब्दकोशे नास्ति। यथा एका कृतिः इति कृ धातुः इत्युक्ते डूयिङ्ग् इत्यर्थे अस्ति, करोति। तत्र यत् कृतम् अस्ति तत् सा कृतिः। जो जिसको किया जा सकता है वो कृति है। उदाहरणार्थम् आकृतिः इति एकं शेप् कर्तुं शक्यते। वयं निर्माणं कुर्मः। पुनः कृतिशब्देन ग्रन्थः अपि उच्यते। मया एषा कृतिः रचिता। अ, ऐसा कृति को मैंने रचना किया। अ, एवं तत्र कृतिः इत्यपि उच्यते ग्रन्थस्य विषये अपि। पुनः अन्यत् कृतिः इत्युक्ते मम मम कृतिः, मेरा कृति है, मेरे द्वारा किया गया है, कृतिः इति। पुनः यथा एकं किमपि डिज़ैन् आधुनिककाले कृतयः बहवः भवन्ति। यथा एकं सैटेलैट् निर्माणं कर्तव्यमस्ति चेत् तत्र कंप्यूटर मध्ये एका कृतिः निर्मीयते, एक कृति को बनाते हैं। पुनः स्थूल रूपेण एका कृतिः निर्मीयते, स्थूल रूप से भी एक कृति को बनाते हैं। तर्हि कृतिः इति तत्सर्वम् उच्यते। पुनः तत्र यत्र कुत्रापि भवतु, अधुना एतत् जगत् एका कृतिः अस्ति, ये दुनिया एक कृति है। कृति इत्युक्ते कृतमस्ति, हो चुका है, सा कृतिः। करणीयमस्ति इति कार्यं, करणीयमस्ति कार्यं, कृतमस्ति कृतिः। करने के लिए जो है वो कार्य है, जो कर चुके हैं वो कृति है। यत् कृतमस्ति तत् सा कृतिः इति। तर्हि इदं तु जगत् कृतमस्ति, कृतिः इति। विश्वं कृतिः इति। पुनः
विश्वम् इति कृतिः अस्ति। सूर्यः एकः आकृतिः, नक्षत्राणि तत्र कृतयः। एवमेव तत्र अस्माकं पृथिवी, जलं सर्वं कृतं सिद्धमस्ति अस्माकं कृते। अस्माकं गृहम् अस्मान् यद् रक्षति, शरीरम् एका कृतिः अस्ति। तर्हि कृतिः इत्युक्ते यद्यत् कृतं तत् कृतिः। अत्र भाष्ये दत्तं पुरुष प्रयत्नं कृतिः इति। पुरुष प्रयत्न जो होता है वो कृति है। तर्हि पुरुषः इत्युक्ते पुरुषोत्तमः पुरुषः अपि अस्ति, पुनः एषः अपि अस्ति, मानवः अपि अस्ति। तत्र मानवः अपि यत्किमपि करोति तत्र पुरुषोत्तमस्य शक्त्या एव करोति खलु। परम शक्ति के ही माध्यम से करता है। तत्र तर्हि कृतिः इत्युक्ते परमात्मनः एव नाम यत्किमपि कृतिः अस्ति सोऽपि परमात्मा एव इत्येवम् अस्ति चिन्तनम्। अ, इत्युक्ते सर्वत्र परमात्मा अस्ति, सः सर्वरूपः अस्ति, सभी रूप का है। अतः सर्वस्य सम्मानं दातव्यं, सर्वत्र सद्भावः भवेत्, पुनः सर्वत्र सद्विचारं कुर्यात्, सर्वत्र सद्दर्शनं कुर्यादित्येव उच्यते। सद्दर्शन ही करना है। यद्यत् सत् स परमात्मा, जो सत है वही परमात्मा है। यद्यदस्ति तत्सर्वं सत, जो है वो सब कुछ सत है। यद असत यदस्ति यदस्ति इति भासते तत्सर्वं न सत, जो है ऐसा लगता है वो सब कुछ सत्य नहीं होता है। असत भी कभी कभी है, ऐसा लगता है एवं भासते। अस्तु एतावत् एतस्य विषये भवतु। तत्र आचार्याः शङ्कराचार्याणाम् एकं तत्र पङ्क्तिः अस्ति। अत्र प्रमाणा वेदान्ता गुरवो अनुभवस्तथा इति आगच्छति। अत्र प्रमाण तत्र पूर्णवाक्यं किमस्ति इति एकवारं अ, वदामि। तत्र प्रमाण यथा यत् ज्ञानं वदन्ति ते गुरवः अनुभवस्तथा इत्येवं एतस्य विषयस्य तत्र प्रमाणं किमस्ति, भवन्तः यद्वदन्ति तत्र प्रमाणं किमस्ति, ज्ञानम् इति यद्वदन्ति तत्र प्रमाणं किं, वहाँ पर प्रमाण क्या है। अत्र प्रमाणा वेदांताः, यहाँ पर प्रमाण है वेदांत। केवलं वेदांताः न सन्ति, मम गुरवः, मेरे गुरव, यथा वेदांताः वदन्ति गुरवोऽपि तदेव वदन्ति इत्युक्ते तत्र भेदः नास्ति इति। मम गुरवः इत्युक्ते ते तु ज्ञानिनः एव, वेदाः इत्युक्ते ज्ञानमेव, ते ज्ञानिनः गुरवः। पुनः तृतीयम् अनुभवस्तथा, मम अनुभवः अपि एवमेव अस्ति, अन्यत् नास्ति। तर्हि एतदेव प्रमाणम्। अन्यथा भवान् तत्र चिन्तयतु इति, साक्षात् तेषाम् अनुभवं ते कथयन्ति इति अस्ति। अधुना तदेव अस्माकं पुरतः अस्ति। यदि अस्माकमपि तथैव भवेत्, अतः प्रमाणा वेदान्ताः गुरवः अनुभवस्तथा इति, सर्वान्ते अनुभवः इत्यपि भवेत् सर्वेषां विषये। नो चेत् तत्र लाभः नास्ति। पुनः अनुभवं विना तिरस्कारेणापि लाभः नास्ति। अनुभव के बिना तिरस्कार करने से एतत् सर्वं न सम्यक् इत्येवं अ, विरुद्धानुभवं क्रियते चेदपि तत्र नष्टः एव भवति इति। अ, एतत् एकमस्ति। पुनः कृतज्ञः कृतिः अपि स एव अस्ति इत्युक्ते यत्किमपि कृतिः अस्ति तदेव विश्वम् इति विषये यदा चिंतनं वयं कृतवन्तः, विश्व शब्द के ऊपर जब हमने चिंतन किया तदेव अग्रे कृतिः इति। तर्हि सर्वत्र परमात्मा अस्ति, ईश्वरः इति अस्ति। कदाचित् पश्यन्तु, अस्माकं मनः सूक्ष्मः अस्ति,
स्थूलेन भोजनेन सूक्ष्ममनसः परिवर्तनं भवति वा न वा? भवति। अथवा स्थूलेन नमस्कारेण सूक्ष्म सूक्ष्मे हृदये अथवा सूक्ष्मे अन्तःकरणे सन्तुष्टिः भवति वा न वा? तत्रापि भवति। अ, तत्र स्थूलेन विषयेण अन्यत् सूक्ष्मं ज्ञायते खलु। स्थूलपदार्थः अपि सूक्ष्मस्य प्रति आधिपत्यं कदाचित् तदपि करोति। इत्युक्ते ज्ञानार्थं स्थूलपदार्थानामपि सहकारः अस्ति। सूक्ष्मपदार्थानां तु अस्ति एव। इत्युक्ते तत्र किमपि व्यर्थम् इति नास्ति जगति। अ, कोई भी व्यर्थ चीज़ नहीं है। सर्वेषामपि उपयोगः अस्ति। सर्वेषामपि विशेष उपयोगः अस्ति। सभी पदार्थों का विशेष-विशेष उपयोग है। तर्हि परमात्मा तद्भिन्नः अस्ति इति चेत् परमात्मा अपि जगति विद्यमान एक वस्तु इति। वस्तुसदृशः एव भवति। अधुना परमात्मा एकत्र जगत् भिन्नः, जगत् से अलग है। एतत् सर्वं पदार्थैः एषः पदार्थः यथा एतत् कार्यं करोति, परमात्मा अन्यत् कार्यं करोति। तत्र भेदः कः? समानता अस्ति खलु। परमात्मा ऐसे यथा एकः किम् एकं लघु पात्रं तस्य कार्यं सम्यक् करोति, उसका काम ठीक तरीके से करता है। तादृशः एव एक पात्र जैसा ही परमात्मा इस दुनिया में एक अलग वस्तु है। एकः भिन्न वस्तु अस्ति, इस दुनिया में विद्यमान भिन्न वस्तु है परमात्मा। तर्हि सः एतत् करोति। अलग क्या है, प्लेट वो इतना छोटा होता है, परमात्मा एतावत् बृहत् भवति। प्लेट का एक लक्षण है, उसका एक लक्षण है, किंतु प्लेट जैसा ही परमात्मा इस दुनिया में है। एवं तत्र भवति। अ, अथवा एक लघु अ, पिपीलिकावत् परमात्मा अस्ति। सः किञ्चित् बृहदस्ति, एषा किञ्चित् कनिष्ठ तत्र वामना अस्ति इत्येवम् एषः एव भेदः इत्येवं चिन्तनम् आगच्छति। किन्तु तथा नास्ति। परमात्मा इत्युक्ते सः सर्वशक्तः, सर्वज्ञः, सर्ववित् कथं भवति? सर्वः अस्ति चेदेव सर्वज्ञः भवति। वो सब कुछ होकर ही सब कुछ जो सब कुछ है, वही सब कुछ जानता है। यः सर्वमस्ति स एव सर्वं जानाति। यः सर्वमस्ति स एव सर्वशक्तः अस्ति। जो सब कुछ है, वही सब सब कुछ करने का शक्ति रखता है। यथा यदि सर्वं नास्ति, यथा प्रधानमन्त्री इति मास्तु। अधुना किमपि यन्त्रं वयं प्रयोगं कुर्मः, तत्र यन्त्रस्य शक्तिः अस्ति, मम शक्तिः तु नास्ति। मिक्सर् इति वयं पाककरणाय प्रयोगं कुर्मः। यदि ममैव सर्वशक्तः अहमस्मि, मैं ये बना सकता हूँ, मिक्सर में मिक्स कर सकता हूँ। अ, एवमस्ति चेत् अस्तु, अहं सर्वशक्तः इति भवति वा? हाँ, एतदर्थं शक्तः। बहुशक्तः इति वक्तुं शक्यते। बहुत कुछ मैं कर सकता हूँ, तो बहुशक्तः इति। सर्वशक्तः इति कदा भवति? तत्र मिक्सर् यत् कार्यं कर्तुं शक्नोति, अहमपि तत् कर्तुं शक्नोमि, मैं भी कर सकता हूँ। ममापि तत् सामर्थ्यमस्ति इति। तद्विना अपि, मिक्सर् विनापि इति। तादृशम् इति। तर्हि अधुना मिक्सर् इत्यस्य उपकरणस्य प्रयोगः किमर्थमस्ति? अधुना जगत् निर्माणार्थम् अथवा यत्किमपि सञ्जायमानमस्ति, तत्र एतत् सर्वं सृष्टिः किमर्थं, अन्यत् किमपि सृष्टिः किमर्थं करोति परमात्मा? दूसरा कुछ सृष्टि क्यों करता है? स्वयं अशक्त है तो कर सकता है। अ, एवमपि भवितुम् अर्हति। तर्हि सः सर्वशक्तः अस्ति, सब कुछ कर सकता है। सर्वः भूत्वा सर्वं करोति इत्येवं तत्र अ, आगतः विषयः अस्ति। एतद्विषये सम्यक् रूपेण चिन्तनं करणीयं। तत्र सर्व सर्वशक्तः इति। एतत् किमर्थम् आगतं? कृतज्ञः कृतिः आत्मवान् इति। कृतिः इत्युक्ते जो कृति है, आकृतियाँ हैं, सूर्यः, चन्द्रः, पृथिवी अथवा यत्किमपि कृति अस्ति, गृहं, भवनं, जो भी कृतियाँ हैं, वो भी परमात्मा का नाम है, ऐसा
विष्णु सहस्रनाम में लिया गया एवं स्वीकृतमस्ति। तस्य भावः एवमस्ति इति मम मनसि आगतम्। उस ग्रंथ का भाव ऐसा हो सकता है, ये मैंने कहा। तत्र किमपि विरोधः तत्र अस्ति चेत् वक्तुं शक्नुवन्ति। विरोधः अथवा किमपि इतोपि उत्कृष्ट चिन्तनं भवितुम् अर्हति तर्हि वदन्तु। पुनः अन्तिमतया आत्मवान् इति स्वमहिमा प्रतिष्ठितत्वात्, स्वमहिमा प्रतिष्ठितत्वात्। आत्मवान् इत्युक्ते आत्मा अस्य अस्ति। आत्मा बुद्धिमान् इत्युक्ते बुद्धि इसका है इसीलिए बुद्धिमान्। आत्मा अस्य अस्ति इति आत्मवान् इति तथा न स्यात्। स्वमहिमा प्रतिष्ठितत्वात् आत्मवान्। स भगवः कस्मिन् प्रतिष्ठित इति स्वे महिम्नि इति श्रुतेः। इत्युक्ते वो भगवान्, सः भगवान् कुत्र प्रवेशं कृतवान् अस्ति, तस्य प्रतिष्ठा कुत्र अस्ति, उसका प्रतिष्ठा कहाँ पर है। स्वमहिम्नि, खुद के महिमा में उसका प्रतिष्ठा प्रतिष्ठा है। स्वस्य महिमायां वो प्रतिष्ठित है, उसके महिमा में ही वो प्रतिष्ठित है इति तत्र उच्यते। तर्हि आत्मवान् इति शब्दस्य एवम् अर्थः अत्र दत्तः। आत्मवान् इत्युक्ते इतोपि किमपि एतस्य शब्दस्य यथार्थज्ञानम् इतोपि सम्यक्तया न जातं मम। यथार्थ ज्ञानम इत्युक्ते जिस भावना से आत्मवान कह रहे हैं वो भावना, यथा व्याख्यानं किंचित दृष्टम। व्याख्याने स्वमहिमा प्रतिष्ठितत्व, खुद में स्थित होता है। तर्हि आत्मवान इत्युक्ते आत्मा के साथ ही, आत्म इत्युक्ते स्वयमेव स्वयं इति, स्वयमेव स्वं बोधयति, खुद को खुद ही परिचय दे सकता है, स्वयमेव परिचयं दातुं शक्नोति इति। कुत्रापि अन्यत्र एतत् शब्दम्, एतादृशं शब्दं वारं वारं वयं प्रयोगं न कृतवन्तः, बार बार प्रयोग हमने नहीं किया, तो और भी अच्छे तरीके से जान सकते हैं। आत्मवान। हाँ, अस्तु। आत्मा इति शब्दस्य अर्थः कः इति एकवारं पश्यामः। पूर्वम् आत्मा इति शब्दः परमात्मा इत्यत्र आगतम्। आत्मा इति शब्दस्य स्वयम् इति इत्येवम् अर्थः अस्ति। आत्मा इति शब्दस्य, पश्यामि एकं क्षणं, कोष्ठे पश्यामि। आत्मवान् इति अस्ति खलु, अतः आ अहम् आत्मन् इति शब्दः सेल्फ इति एवं, सेल्फ इत्युक्ते खुद में ही रहता है, आत्मवान भवति इति। इत्युक्ते सः कथं भवति, खुद में आत्मवान, स्वस्मिन् भवति इति, स्वयं भवति। सेल्फ को, वो सेल्फ ही है, तत्र किमपि अन्यत् नास्ति इति। आत्मवान् इत्युक्ते सः, तस्य परिवर्तनं नास्ति, सः अन्यस्मिन् स्थाने न भवति। ये अ, एतत् इतोपि स्पष्टतया कथं वक्तव्यम्। आत्मवान् तदेव सोल, लाइफ, नेचर इत्यादि अर्थाः सन्ति। बॉडी माइंड इत्यादि अर्थाः अपि सन्ति। आत्मशब्दस्य देहः इत्यपि अर्थः अस्ति। कथं तत्र भिन्न भिन्न प्रयोगे भिन्न भिन्न रूपेण प्रयुक्तम् अस्ति, भिन्न भिन्न रूप से प्रयुक्त है। सूर्य आत्मा इत्येवम् उच्यते, सूर्य को भी आत्मा कहते हैं। तर्हि आत्मा इत्युक्ते मूलपदार्थः इत्येकं, पुनः आधारः इति, स्वयम् इति, स्वयं। यथा क्षीरं स्वस्मिन् तिष्ठति वा, खुद क्षीरवान अस्ति वा। दूध दूध को रखता है क्या, सर्व दूधवान अस्ति वा, नास्ति। सः तो एतद् भविष्यति, किं भविष्यति,
क्या हो जाता है, घी बन जाता है अथवा दधि भविष्यति। क्षीरः क्षीरवान् नास्ति। किमर्थम? क्षीरः तो नश्यति, वो तो नष्ट हो जाता है। एवं पुनः एवमेव बहवः पदार्थाः परिवर्त्यमानाः। स्वात्मा स्वस्मिन् नास्ति। खुद के आत्मा खुद में नहीं होता है। यथा उदाहरणार्थम एतस्य शरीरम् इत्येव चिन्तयामः। शरीरम् आत्मा बाल्यशरीरं, मम बाल्यशरीरं स्वयम् इति चिन्तयामः। स्वं खुद, आत्मा शब्दस्य स्वयम् इति। मम बाल्यशरीरं खुद खुद को रखता है क्या? बाल्य शरीरम इति प्रयोगः अस्ति, तस्य स्वम अस्ति वा? उसका आत्मा अभी है क्या? आत्मा इत्युक्ते उसका स्वत्व, स्वयं इति, उसका स्वयं अभी है क्या? नास्ति। बाल्य का स्वयं खुद के हाथ पर वो नहीं है, तस्य आत्मा तो भिन्नमेव अस्ति। बाल्य शरीर का आत्मा भिन्न ही है, अधुनातन आत्मा भिन्नमेव अस्ति। इत्युक्ते तत्तु स्वतन्त्रं किमपि आत्मा नास्ति। आत्मा इत्युक्ते स्वत्वं, खुद पन किंचित कालम भवति, किंचित आगच्छति, तदपि अन्येन आगच्छति, दूसरों से वो मिलता है। खुद का कुछ नहीं है। शरीरम इति बाल्य अधुनातन शरीरमेव, शरीरस्य स्वत्वं किमस्ति? एकं तु पृथिव्याः अंशः अस्ति, जलस्य तेजोंशः, पुनः आकारे अस्माकं पितॄणाम् अंशः, हमारे पितृजनों का अंश है आकार। तत्र अस्माकं शरीर आकारः अस्माकं ज्येष्ठानां प्रभावः अस्ति। तर्हि स्वात् अ, तत्र आत्मवान् इति एतस्य किमपि आत्मा इत्येव नास्ति खलु। तत्र आत्मवान् इति नास्ति शरीरं। शरीरस्य आत्मा, तत्र आत्मा अन्तः अहम् अहम् इति यः अस्ति, आत्मा अस्ति। अहम् इति शब्दस्य तात्पर्यम्, अहम् शब्द का तात्पर्य है आत्मा है। यदि अहं शरीरं, यदि यदि अहं शिलाखण्डः अस्ति इति, शिलाखण्डस्य स्वत्वम् आत्मा इति। अवगच्छन्ति वा आत्मा शब्दस्य अर्थः? आम्। तत्र स्वत्वम् इति एक्स्प्लेन् सम्यक् रूपेण दातव्यम् इतोपि। तर्हि शिलाखण्डस्य स्वत्वम् आत्मा, शिलाखण्ड आत्मवान् इत्युक्ते उसका स्वत्व सर्वदा भवति वा न भवति इति। सूर्यस्य स्वत्वम् अस्ति, अधुना अस्ति, गतदिने अस्ति, श्वः अस्ति, किन्तु बहु कालानन्तरं सूर्यस्य यदा नाशः भवति तदा, इति चेत् सूर्यस्य स्वत्वं स्वत्वं नास्ति, तत्तु अन्येषां कस्यचन प्रकाशः तत्र आगतः अस्ति दूसरों का। अथवा मम विद्या इति अहं चिन्तयामि, मम ज्ञानं, मेरा ज्ञान, मया पठितं ज्ञानं, मेरे द्वारा पढ़ा हुआ ज्ञान है, मम पाण्डित्यम् इत्येवं यदि अहं चिन्तयामि, तर्हि तत्तु आत्मवत् नास्ति। आत्मवत् इत्युक्ते तत्र वस्तुतः पांडित्यमेव यदि प्रकाशते, वास्तविक पांडित्य जो प्रकाशित होता है वही आत्मवत् है। आत्मवत् इत्युक्ते पांडित्यं तत्र अस्ति इति। यदि अन्यैः चतुर्भिः श्रुतम् अथवा केनापि ग्रन्थेन पठितम् अथवा केनापि उक्तम्, अहं केवलं टेप रिकॉर्डर सदृशं रेकॉर्ड करोमि, तर्हि तत् आत्मवत् इति न भवति। वो आत्मवत् ऐसा नहीं हो सकता है। आत्मवत् इत्युक्ते वस्तुतः स्वयं अस्ति इति, खुद में खुद है, स्वस्मिन् स्वयं अस्ति, अन्येन नागतम्, दूसरों से नहीं आया है, स्वयमेव अस्ति इति। इत्युक्ते अहम् अहं ज्ञानी इति यदि अहं चिन्तयामि, अहं ज्ञानी, सर्वेपि अज्ञानिनः, अ, अहम् अहं रामायणं जानामि, अहं महाभारतं जानामि, तत्त्वं जानामि, शास्त्रं जानामि, भगवन्तं जानामि,
इत्येवम् अभिमानः अस्ति चेत् अ, तत्र अक्षरं भवान् जानाति वा? तत्तु स्वत्वं नास्ति, तत्तु अन्यत्र आगतं। यदि केवलम् अक्षरम् अवशिष्यते, तर्हि तत्तु आत्मवत् इति भवति। यदा ज्ञानी ज्ञानी कश्चन अस्ति, तस्य प्रणामं कुर्मः, तत्र यत् आत्मवत् भवति, वो आत्मवत् ज्ञानं भवति। आत्मवत् ज्ञानम् इत्युक्ते किमपि अन्यत् नास्ति। अन्य अन्य कोई मैं ज्ञानी हूँ, मैं कर्ता हूँ, अहं करोमि, अहम् एतत् करोमि, तत् करोमि, मम सामर्थ्यम् एवमस्ति। सामर्थ्यं कस्य अस्ति? शरीरस्य अस्ति। शरीरं कस्य अस्ति? मृत्तिकायाः अस्ति। तर्हि आत्मा कुत्र अस्ति? आत्मविहीनः जातः तत्र। आत्मविहीनः इत्युक्ते सेल्फ ही नहीं है, किन्तु सेल्फ अस्ति। सेल्फ ही नहीं है, किमपि सेल्फ इति नास्त्येव, स्वस्य इति नास्त्येव, स्वत्वम् इति नास्त्येव, तथापि स्वयम् अस्मि इति। खुद का कुछ नहीं है, लेकिन खुद में ही हूँ, एवं स्वयं तत्र चिन्तनं भवति। जीवने अस्माकं सर्वेषां भवति। तर्हि तत् आत् आत्मवत् नास्ति, वो आत्मवत् नहीं है। इति अर्थः। आत्मवत् इत्युक्ते किमपि सौल् अस्ति शरीरस्य अन्तः इत्येवम् अर्थे अत्र प्रयोगः अस्ति इति उम, मम मनसि नास्ति। आत्मवान् इत्युक्ते खुद ही आत्मा है। आत्मा का भी एक आत्मा होता है क्या? आत्मस्यापि आत्मा भवति वा? आत्मवान् इत्युक्ते अ, तथा नास्ति। आत्मवान् इत्युक्ते स्वयं अस्ति इति। स्वस्य अस्तित्वं स्वस्मिन्नेव अस्ति। परमात्मा कुत्र अस्ति? स्वस्मिन्नेव अस्ति। अ, तत्र घृतं तत् घृतस्य अस्तित्वं किञ्चित् कालमेव भवति। तत्तु घृतम् अन्यत्र अस्ति। घी, ओह! मैं ही घी हूँ, मैं सर्वश्रेष्ठ हूँ घी। तत्र किंतु तस्य अस्तित्वं स्वत्वम् अन्यस्य अस्ति, उसका आत्मा दूसरे का है। घी मध्ये तत्र क्षीरम् अपि तस्य क्षीरे अपि स्वत्वम् अस्ति तस्य, पुनः एवमेव अन्यस्य अन्यस्य स्वत्वम् अत्र आगतं, तदेव अहम् इति वयं चिन्तयामः। एवमेव शरीरं, मम वचनं यदस्ति एकैकम् अक्षरमपि अन्येन आगतम्। एक-एक अक्षर को भी मैंने स्वयं सृष्टि नहीं किया। तत्तु अ, एवमस्ति। शरीरं स्वस्य नास्ति। शरीरे विद्यमान आहारस्य अन्नमय शरीरं, जो अन्नमय शरीर है, तत्तु अन्नं तु मया न निर्मितं। पुनः तत्र यत्किमपि बुद्धिः अस्ति, तत्तु मया न निर्मितम्। अहङ्कारः, चित्तं यत्किमपि अस्ति, तत्रापि यत् ज्ञानमस्ति, किमपि मया न निर्मितं। तर्हि स्वयम् इति किमस्ति? स्वयम् इति केवलम् उपरिष्टात् अस्ति, ऊपर से है, किंतु स्वयम् इति अन्यत् किमपि नास्ति। सर्वं परमात्मनः एव अस्ति। एवम् अस्ति। अस्तु, इतोपि सम्यक् एतद्विषये चिन्तनं भवतु सर्वेषामपि। तदेव यदेव विद्यया करोति तदेव वीर्यवत्तरं भवति इति वेदवचनं। जो विद्या विद्या जानकर करता है, वो बहुत ही वीर्यवत्तर इत्युक्ते बहु बलयुक्तं भवति। जो भी काम हम जान के करते हैं, वो बलयुक्त भवति इति। तर्हि वयं चिन्तयामः, वयं भक्तिं कुर्मः, भक्ति करते हैं। तर्हि भक्ति इत्युक्ते एव न जानीमः, भक्ति का अर्थ ही पता नहीं, किन्तु चिन्तयामः भक्तिं कुर्मः इति। अथवा वयं पदप्रयोगं कुर्मः। हर रोज बहुत सारे पदों का, वाक्यों का प्रयोग करते हैं। उसके बारे में हमें जानकारी जानकारी ही नहीं है, सम्यक् रूपेण जाने नैव जानीमः। तथापि अहं जानामि इति चिन्तयामः। तर्हि तस्य फलम् अल्पं भवति। यद् विद्यया करोति, विद्या के साथ एक शब्द भी हम प्रयोग करते हैं, उसका परिणाम बहुत ज़्यादा रहता है। एकं शब्दमपि विद्यया वयं प्रयोगं कुर्मः, परिणामः बहु भवति इति अस्ति। तर्हि ज्ञात्वा कर्तव्यं जीवने यत्किमपि कुर्मः। ततः एव वयं
विष्णुसहस्रनाम इत्यादि पठनद्वारा अवगन्तुं, यथा अस्माकं संस्कृतिः अस्ति, निरायासम् अत्र एतस्य संस्कृतेः परिचयः बाल्यादारभ्य जातः, निरायास, कोई भी आयास के बिना। पुनः अस्माकं पूर्वजैः करुणया दत्तमस्ति, करुणा से इसको पढ़ो, इसको समझो एवं दत्तं। किमर्थं? समाजे अव्यवस्था न भवेदिति एकं। पुनः ज्ञानं यदस्ति, यद् लाभं ते प्राप्तवन्तः तद् एते अपि प्राप्नुवन्तु इति। तर्हि तत्सर्वं निरायासेन वयं स्वीकृतवन्तः, तर्हि तस्य त्यागः न करणीयः। तद्विषये सम्यक् रूपेण ज्ञातव्यम्, अच्छे तरीके से जानना है, जानकर करना है। क्षम्यतां, हम्म, निरायास इत्युक्ते किमपि श्रमं विना इति, वितौट् एनी श्रम, कष्टं विना। किमपि कष्टम् आसीत् वा अस्माकं कृते भगवद्गीता इति वचनं श्रोतुं? भगवद्गीतां कश्चन पाठितवान् केनापि माध्यमेन, किमपि उपासनां कुर्मः, भगवदुपासना अथवा पूजादि कर्म कुर्मः, किन्तु वयं किं जानीमः तद्विषये? तत्र ज्ञातव्यं बहु अस्ति इति अस्ति। भवतु, अधुना समापयामि। मम मनसि यथा मम परिस्थितिः, मम जीवनं यादृशम् अस्ति, तदनुगुणं मम वाक्यानि चलन्ति, उसके अनुसार मेरे वाक्यों का क्रम होता है। मम जीवनानुभवः, मम जीवनम् इत्यादि अनुगुणं क्रमशः अहं वदामि। मम बुद्धौ ये ये विषयाः प्रकाशन्ते, तत्सर्वम् अहं वदामि। यावदुपयुक्तमस्ति तावत् स्वीकुर्वन्तु। जितना उपयुक्त है उतना ले लीजिए। मेरा जीवन के अनुसार ही वचन आते हैं। अहं तु तत्र सर्वस्वरूपः तो नास्मि, सब कुछ सभी का स्वरूप में नहीं हूँ। सर्वत्र पश्यन्तु अत्रापि पश्यन्तु इत्येवं वदामि। सब जगह देखिए, सब जगह सुनिए, सब जगह ज्ञान लीजिए। सर्वत्र सर्वैः साकं ज्ञानं स्वीकुर्वन्तु, सद्विचारं स्वीकुर्वन्तु, सभी के साथ सद्विचार लीजिए, मुझसे भी लीजिए। केवलं मत्पक्षतः यद्यदुच्यते तदेव सर्वम् इति अहं न वदामि। मम अनुभवानुगुणं वदामि, मेरे अनुभव के अनुसार सब कुछ बोल रहा। किंतु सर्वस्य अनुभवः द्रष्टव्यः। सब कुछ समझने के लिए सब कुछ समझना पड़ता है। तर्हि सर्वं ज्ञातव्यमस्ति। सब कुछ जानने के लिए सब कुछ होना पड़ता है। सर्वं भवितव्यं भवति इति। अत्र देशे तावत् अ, सर्वत्रापि अ, गोहत्यां सर्वेपि अ, अत्यन्तक्रूरतया कुर्वन्तः अ, सन्ति। अ, वदतु अग्रे। ऐ एतावदुक्त्वा सः गतवान्। किमपि तत्र नेट्वर्क् समस्या इति किमपि अस्ति, किमपि गोहत्या विषये अस्ति। गोहत्या इति अस्माकं प्राणिनां विषये भावना अस्ति, तर्हि वयम् एतद्विषये चिन्तयामः। किन्तु वस्तुतः मानवतायाः हत्या अपि जायमाना अस्ति। स्वयमेव मानवाः परस्परं स्वस्यैव हननं कुर्वन्ति। आत्महनो जनाः इति वदन्ति खलु, खुद का ही हनन कर रहे हैं। तत्र अहम् अन्येषां हननम् इति अस्ति, आत्महनो जनाः सन्ति सर्वत्र। आत्मा खुद को ही नाश नाश करने वाले, खुद को ही गिरा देने वाले लोग हैं। हम्म, तर्हि तद्विषये वयमपि तादृशाः न भवेमः, आत्महनाः न भवेम। यथाशक्ति सम्यक् रूपेण तत्त्वाध्ययनं, तत्त्वसाधनां कृत्वा, तत्त्वसाधना करके तत्र जगत् परिवर्तनं कर्तुं शक्यते इति अस्ति। स्वपरिवर्तनेन एव जगत् परिवर्तनं भवति। यदि स्वस्य परिवर्तनं विना जगत् परिवर्तनं कुर्मः चेत् नैव शक्यते। शतसिद्धम् अस्ति। जगत्तु
चलति अस्माकं हस्ते स्वस्य उपरि नियंत्रणम् अस्ति, जगतः उपरि तु अस्माकं नियंत्रणं नास्ति। दुनिया के ऊपर हमारा नियंत्रण नहीं है, खुद के ऊपर है। जहाँ पर नियंत्रण है उसको ठीक करते हैं। स्वातन्त्र्यं दत्तवान् अस्माकं कृते परमात्मनः सृष्टिः अस्ति। मानवशरीराय स्वातन्त्र्यमस्ति किञ्चित् सत्कर्म कर्तुं, पुनः ज्ञानं प्राप्तुं मानवशरीरं तादृशम् अस्मभ्यं लब्धमस्ति। ही तस्यैव परिवर्तनं, स्वपरिवर्तनम् इत्येव मुख्यं। खुद का परिवर्तन ही मुख्य है, जगत् परिवर्तनं स्वयं भविष्यति। भवतु, अधुना समापयामः। किमपि वक्तव्यमस्ति वा? मध्येपि वक्तुं शक्नुवन्ति, बीच में भी बोल सकते हैं। अधुना किमपि अस्ति चेत् वदन्तु, नो चेत् समापयामि। किरण मोहन जी, कृष्णा मोहन जी, कहाँ से है आप? कुतः अस्ति? श्रूयते वा? अस्तु, भवतु, अधुना समापयामि। पुनर्मिलामः। श्रीकृष्णार्पणमस्तु। किमपि वदति वा वर्षा भगिनी? धन्यवादः एवं कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु। धन्यवादः।